याः पृथिवीं वगसोन्दन्तु शुक्रास्तानः पश्यकृस्यो न भवन्तु शिवेन वाचक्षुषा पश्यता पश्यवजातनुवोपस्पृशतत्वचं मे प्रवागो अग्निगौरप्सुषतो हुवे भौमयवर्चोबलमोजो निधत्ता यदतः सम्प्रगतेरहावनदताहते तस्मादानद्यो नाम स्थिता वो नामानि सिन्धवः यत्प्रेषिता वरुणेन दास्ये भगो समवल्गता तदा आप्नोदिन्द्रो वो गतिस्तस्मादापो अनुस्तना अपगामकृष्यन्द्रमाणाभिवरतपोहितम् इन्द्रो वशक्तिभिर्देवे तस्मात् वारणामवोहितम् एको देवो अप्यतिष्ठत्स्यन्दमाना यथा वशम् उदानिशुर्महेरिति तस्मादुदकमुच्यते आपो भद्राकृतमिदापासुरग्ने सोमो बिभ्रत्यापयित्ताः तीव्रोरसोमसभृतामरङ्गमामा प्राणेन सह वर्तसागन् मन्ये भेदानो अमृतस्य तर्हि हिरण्यवर्णाद्रवञ्यदावः अपोहिष्ठामयोपवस्थानपूर्जेतुधादना महेरणाय चक्षसे योपश्यवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः तस्मारङ्गमामवो यस्य क्षयाय जन्मथा आपो जनयच्छातनः विषयस्वान्तरिक्षे तस्पृथिव्या सम्भव ब्रह्मवर्तसमसि ब्रह्मवर्तसा यत्वा अपाङ्गृहाति आप्यायस्व समेतते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गथे आप्यायस्व मदिन्दमसोम विश्वाभिरोतिभिः भवानस्य प्रथस्तमः सन्तेव यागं समयन्तवाजास्तं वृष्णियान्निभिमातिशाः आप्यायमानो अमृताय सोमदिविश्ववागस्युत्तमानि धिष्वा सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादि भवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो घोरेभ्यो घोरेभ्यो घोरघोरथरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते यशुदिस्तवारेऽस्मन्निधेहितं नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां मतये नमो नमस्तस्मिन्दराय पिषेमते पथीनां मतये नमो नमो बभ्युषाय विव्याधनेन्नानां मतये नमो नमो हरिकेशाय उपवीदने पुष्टानां मतये नमो नमो भवस्य हेत्ये जगदां मतये नमो नमो रुद्राय तताविने सूताजाहन्त्याय जवनानां मतये नमो नमो रोहिताय स्थपतये वृक्षाणां मतये नमो नमो मन्त्रणे वाणिजाय कक्षाणां मतये नमो नमो भुवन्तये वारवस्कृताय औषधीनां मतये नमो नमो उच्चैर्घोषाय क्रन्दयते पत्नीनां मतये नमो नमः कृत्स्नवेदाय धावते सत्त्वनां मतये नमः नमः सहमानाय व्याधिना व्याधिनीनां मतये नमो नमः गुभाय निषङ्गणे स्तेनानां मतये नमो नमो निषङ्गणे श्रुतिमते तत्कराणां मतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां मतये नमो नमो नितैरवे परितराजारण्यानां नमो नमो समद्भ्योनक्तञ्जरभ्यः प्रकृन्दानां मतये नमो नमो उष्णेषणे गिरिजराजकुलञ्जानां मतये नमो नमः इषमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिधानेभ्यश्च वो नमो नमः आयच्छद्विसर्जद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसेनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमो गणाभ्यस्त्रिगृह्मतेभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलाले वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शिकृतभ्यो तन्मकृद्भ्यश्च वो नमो नमो मृगजभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विष्टाय च नमो नमो ह्रस्वाय च वामनाय च नमो बृहदे च वृषीयसे च नमो वृद्धाय च समृद्धने च नमो अग्र्याय च प्रथमाय च नमः अशवे च जराय च नमः शीघ्रियाय च शीभ्याय च नमो ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमो मध्यमाय च अपगलभाय च नमो जघन्याय च बुद्धिन्याय च नमः स्तोभ्याय च पृथर्याय च नमो खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोचने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुदिमते च नमस्तीक्ष्णे च वेदायुधने च नमः स्वायुधाय च तुन्मने च नमः सृत्याय च पथ्याय
कूप्याय च वट्याय च नमो वर्ष्याय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमो ध्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृंगाय च पशुपतये च नमो उग्राय च भीमाय च नमो ग्रैवथाय च दूरैवथाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ नमः प्रतरणाय चोत्तरणाय च नमः तार्याय च लाद्याय च नमः षष्ठ्याय च फेन्याय च नमस्तिगत्याय च प्रवाह्याय च नमः इनन्याय च प्रपथ्याय च नमः किंशिलाय च क्षयणाय च नमः कवर्तिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तलपयाय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च नमेष्ठ्याय च नमः पाकं सव्याय च रजस्याय च नमः उद्रुव्याय च सूर्म्याय च नमः प्रणयाय च प्रणशद्याय च नमो पगुरमाणाय च विघ्नते च नमः अक्षितते च प्रक्षितते च नमो वह्किरकेभ्यो देवानागम्हतयेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमो अनर्हतेभ्यो नमो अमीवत्केभ्यः द्रापेन्थसस्पते दरिद्रनीललोहिता येषां पुरुषाणाम् येषां पशूनां मा भैरम्मा रोमो येषां किञ्चनाममद याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तजानो मृडजीवसे इमागुं रुद्राय तवसे कवर्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमसत्युपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे स्विन्दनातुलं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्जयोऽस्तिमुदराय जयपतादश्यामदवरुद्रप्रणीतौ मानो महान्तमतमानोर्भकं मानवक्षन्तमतमानवक्षितं मानोपथेप्तनमोतमातरं प्रियामानस्तनवोरुद्ररीरुषः मानस्तोकेतनयमानायुषिमानो कौशमानोश्वेश्वरीरुषः वीरान्मानोरद्रभामितोपथिरविष्मन्दो नमसा विधेमते आदात्ते गोघ्नौतपूरुषघ्ने क्षयद्वीराय सुम्नमस्मेदयस्तु रक्षा च नोदितदेव ब्रूह्यता च न शरमयच्छद्विपरहाः स्तुहि श्रुतङ्गर्तसतञ्जवानं मृगन्न भीमोपहत्नमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते स्मनिपबन्धु सेनाः परिणो रुद्रस्य हेतर्वणक्तवरित्वेषस्य दुर्मतिरघाजोः अवस्थिरामकवद्भ्यस्तनश्ममेढ्वस्तोकायतनयाय मृडय मीटुष्टमशवतम शिवो नः सुमनः भव परमे वृक्षायुधन्यसाचकृत्तिमसानाचरपिनाकं बिभ्रताकहि विकृतविलोहितनमस्तेऽस्तु भगवः यास्ते सहस्रकं हेतयोन्यमस्मनिपबन्धुदाः सहस्राणि सहस्रधा बाहवोस्तव हेतयः तासामेषा नो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशोयरुद्रादिभूम्याम् तेषागं शास्त्रयोजने वधन्वान तन्मसे अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्रिकण्ठा शर्वासः क्षमाजनाः नीलग्रीवाश्रिकण्ठाजुमुखं द्रापश्रिताः ये वृक्षेषु तस्मिन्जरा नीलग्रीवा विलोहिताः ये अन्येषु विविध्यन्ति पात्रेषु पिबतोजनान् ये पथामदर्क्षयैलप्रदायव्युधः ये ते यर्थान् प्रतनदीर्घावन्दोनिषङ्गिणः ये एतावन्तश्च भूजागुंसस्य दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वान तन्मसे नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्रातिरदश दक्षिणा दश प्रतीतिरदशोतीतीर्थशोर्द्वास्तेभ्यो नमस्ते नो मृणयन्तु दयन् विष्मोयस्तनोद्वेटितं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षयमामृतात् यो रुद्राग्नव्योऽप्सिजवौषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु तमुष्टु ह्यस्मिषस्तु धन्वायो विश्वस्य क्षेत्रभेषतस्य इक्ष्वामहे सोमनसाय रुद्रं नमोऽभिर्देवमसुरन्दवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोजं शिवाभिमर्षणः एते सहस्रमयुतं वाशा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायजा सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो विष्णुवे मृत्युर्मे पाहि सदा शिवोम् अग्नाविष्णो सजोषसे मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजैभिरागतं वाजश्च मे पृथवश्च मे प्रयतिश्च मे प्रथितिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तं च मासीतं च मे वाक्च मे मनश्च मे आयुश्च मे जरा च आत्मा च मे तनुश्च मे शर्म च मे परम च मे अङ्गानि च मे स्थानि च मे परोगं च मे शरीराणि च मे ज्येष्ठ्यं च माधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे वरिमा च मे पृथिमा च मे वर्ष्मा च मे द्राघुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च मे द्विषश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमाणं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुखं च मे सुपथं च मर्धं च मर्ध्यश्च मे क्लप्तं च मे क्लप्तिश्च मे मतिश्च मे सुमतिश्च मे क्षं च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे सीरं च मे लयश्च मरतं च मे मृतं च मे अक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊर्क च मे सुन्दरता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे शक्तिश्च मे सपीतिश्च मे कृतिश्च मे वृष्टिश्च मे जैत्रं च मे औद्भिद्यं च मे रयश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुत मे प्रभुत मे बहुत मे भूयश्च मे पूर्णं च मे पूर्णतनं च मे क्षितिश्च मे कूजवाश्च मे व्रीहश्च मे जवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे निवाराश्च मे
पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे त्रिपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मापश्च मे विरुधश्च मवौषधश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशुवारण्याश्च यज्ञेन कल्पन्तां वित्तञ्च मे वित्तिश्च मे अग्निश्च महेन्द्रश्च मे सोमश्च महेन्द्रश्च मे सविता च महेन्द्रश्च मे सरस्वती च महेन्द्रश्च मे पूषा च महेन्द्रश्च मे बृहस्पतिश्च महेन्द्रश्च मे मित्रश्च महेन्द्रश्च मे वरुणश्च महेन्द्रश्च मे त्वष्टा च महेन्द्रश्च मे धाता च महेन्द्रश्च मे विष्णुश्च महेन्द्रश्च मे अश्विनौ च महेन्द्रश्च मे वरुतश्च महेन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महेन्द्रश्च मे अन्तरिक्षं च महेन्द्रश्च मे दिशश्च महेन्द्रश्च मे मूर्धा च महेन्द्रश्च मे प्रजापतिश्च महेन्द्रश्च मे अगुंसश्च मे रश्मिश्च मे धाभ्यश्च मे धपतिश्च मोपागुंसश्च मे इन्द्रयामश्च मे इन्द्रवाजवश्च मे मैत्रावरुणश्च मे अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च माग्रहणश्च मे वैश्वदेवश्च मे ग्राह्याश्च मे इन्द्राग्नश्च मे वैश्वदेवश्च मे वृत्प्रियाश्च मे माहेन्द्रश्च मादित्यश्च मे सावित्रिश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारयोजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे दृष्ण्याश्च मे धृतश्च मे तमसाश्च मे ग्रावाणश्च मे स्वरवश्च मे परवाश्च मे दिशवणे च मे द्रोणकलशश्च मे वाजव्यान च मे भूतभृक्च माधवनीयश्च माग्निध्रञ्च मे पचताश्च मे बभृतश्च मे स्वकाकारश्च मे अग्निश्च मे घर्मश्च मे हर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे तिथिश्च मे द्यौश्च मे शक्वरी रङ्गुल ज्योतिषश्च मे अग्नेन कल्पन्तामृक्च मे सामच मे स्तोमश्च मे जुश्च मे दीक्षा च मे तपश्च मृतुश्च मे व्रतञ्च मे होरात्रयोरवृष्ट्या पुराद्रत्सन्दरे च मे अग्नेन कल्पेताम् दित्यवाच्च मे दित्यवहे च मे पञ्चाविश्च मे पञ्चावीच मे त्रिवत्सश्च मे त्रिवत्साच मे तुर्यवाच्च मे तुर्यवहि च मे पष्टवाच्च मे पष्टौहि च मोक्षाच मे वशाच वृषभिश्च मे वेहच्च मे नड्वाञ्च मे धेनुश्च आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां यानो यज्ञेन कल्पतां चक्षुर् यज्ञेन कल्पतां अग्निश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकाच मे त्रिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिकम् वजश्च प्रसवश्चापिचश्चक्रतस्सवश्च मूर्ध्याच व्यष्ण्यश्चाञ्चायनश्चान्त्यश्च भुवनश्च भवनश्चाधिपतिश्च इडादेवहूरमनुर्यज्ञनेर्बृहस्पतिरुक्थामदानि संसिषद्विश्वे देवासु उक्तवाच पृथिवीमा धर्ममाहिकं सेनमधुमनिष्येमधु जनिष्येमधु वक्ष्यामि मधु वदिष्यामि मधुनीं देवेभ्यो वाचमुद्यासकम् सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उतामदत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो अद्यायागस्य पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौ दैत्पुरुषः पादोऽस्येहाभवात्मनः ततो विश्वं चक्रामत शासनानशने अभि तस्माद् विराडजायत विराजोऽधिपूरुषः स जातोऽतिरिच्यत पश्चाद्भूमिमथो पुनः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासीदाज्यं ग्रीष्म इद्मः शरद्धविः सप्तास्यासन्वरिसयः त्रिस्सप्तसमिषः कृताः देवा यद्यज्ञं तन्वानाः अपध्नन् पुरुषं वशुं तयज्ञं वरेष्यः प्रोक्षन् पुरुषं जातमग्रतः तेन देवाय जन्ता साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वभूतः संहृतं वृषदाज्यं पुशोकस्तागश्चक्रे वाजव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः ऋचः सामान्यजज्ञने छन्दागंसि यज्ञने तस्मात् यजुस्तस्मात् अजायत तस्मादश्वा अजायन्त एके चोभयाततः गावो हजज्ञने तस्माज्जाता जावजः यत्पुरुषं यदधुः कतिथाव्य कल्पयन् मुखं किमस्य कौ बाहु का भूरुपादावुच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरो तस्य यद्वैष्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौः समवर्तत पद्भ्यां मृत्युश्रोत्रात् तथा लोकागम कल्पयन् वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं नमसस्तु पारे नामानि कृत्वाभिवदन्निदास्ते धाता पुरस्ताद्यमुदा जहारा शक्रः प्रविद्वान् मृतिशश्चतस्रः तमेवं विद्वान् अमृतैः भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च
विश्वकर्मणः समवर्ततासि तस्य त्वष्टा विदतद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमतैः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भेऽन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां मदमिच्छन्ति वेदसः यो देवेभ्यादपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रजाय ब्राह्मणे ऋतं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वशे ह्रीस्तते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषाणा अमं मनिषाणा सर्वं मनिषाणा तत्संज्ञोरावृणीमहे गातुं यज्ञाय गातुं यज्ञमतये दैवी स्वस्तिरस्तु नः स्वस्तिरमानुषेभ्यः ऊर्ध्वं जिगातुभेषजं शन्नोऽस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 जातवेदसे तु न वामसोममराति यतो निदहाति वेदः नावेव सिंसुन्दुरिदात्यग्निः तामग्निवर्णान्तपसाज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः अग्ने त्वं वारयानव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवादोकायतनयायशञ्जोः विश्वानि निगमहुवेम परमासुतस्तात् तनः परशतु दुर्गाणि विश्वाक्षामद्देवोदिदुरितात्यग्निः रत्नोषिकमेट्योध्वरेषु धराच्चहो दानव्यस्य सत्सि स्वाञ्चाग्नेतरमं विप्रयस्वास्मभ्यं च सौभगमाय जस्वा गोभिर्जुष्टमय योनिषिक्तन्तवेन्द्र विष्णोरन्न सञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवीं लोकहिमादयन्ताम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वामृतमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां तां सौस्मितां हिरण्यप्राकारां आरद्रां ज्वलन्तीं नृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण शतां त्वामृणे आदित्यवर्णे तपसोऽसि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तमाजान्तराजाश्च बाह्या लक्ष्मीः उपैतुमां देवसकः कीर्तिश्रमणिना सह प्रादुर्भूतोऽस्मिनाष्टेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाञ्जनतमे गृहात् गन्धद्वानान्दुरादर्शान् नित्यपुष्टाङ्गरेषणीम् ईश्वरेकं सर्वभूतानां दाम्योपह्वये श्रियं मनसः काममाकुतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयिश्रेष्ठयतां यशः कर्दमेन प्रजाभूतामय सम्भवकर्दमां श्रियं वाचज मे कुले मातरं पद्ममालिनीम् आपस्त्रिजन्तस्निग्धानि चिक्लेतवसमे गृहे च देवीं मातरं श्रियं वाचज मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतङ्गावोदास्योश्वान् विन्द्यायं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् येर्भिर्यदतो नभूनमाप्यायय हरिवो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अथ ते स्याम ब्रह्म प्रावाजिष्मतन्नो माहासीत् ॐ शान्तिः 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 हरिः ॐ पुरस्तात् प्रस्रवन्ति परिष्टात् सर्वतस्त्ययाः आभिरश्वपवित्राभिः श्रद्धां यज्ञमारभे देवा गातुविदः गातुं यज्ञाय विन्दता मनसस्पतिना देवेन वाताज्ञः प्रयुज्यतां तृतीयस्यै दिवः गायत्र्या सोमभृतः सोमपीठाय सन्नयितुम् अकलमन्तरमाददे आपो देवे शुद्धास्था इमा पात्राणि सुन्धता पातङ्क्याय देवानाम् अन्नवल्कमुत सुन्धता पयो गृहेषु पयो अग्नयासु पयो वत्सेषु पय इन्द्राय हविषयेध्रियस्व गायत्री पर्णवल्केन पयस्वामङ्करोत्विमम् अग्निं गृह्णामि सुरथं यामयो भूः योज्यन्तमारोहति सौर्यवह्ने आदित्यं ज्योतिषां ज्योतिरुत्तमं स्वयज्ञाय रमतां देवताभ्यः वसोन् रुद्रानादित्यान्
ఇంద్రేణ సహ దేవతాః తాః పూర్వః పరిగృహ్ణామి స్వాయతనే మనీషజా ఇమామూర్జం పంచదశే యే ప్రవిష్టాః తాన్ దేవాన్ పరిగృహ్ణామి పూర్వః అగ్నిర్హవ్యవాడిహతానావహతో పౌర్ణమాసకం హవిరిదమేషాం మయి అమావాస్యకం హవిరిదమేషాం మయి అంతరాగ్నే పశవః దేవసకం సదమాగమన్ తాన్ పూర్వః పరిగృహ్ణామి స్వాయతనే మనీషయా ప్రజా విశ్వరూపారమంతాం అగ్నిం గ్రహపతిమభిసంవసానాః తాః పూర్వః పరిగృహ్ణామి స్వాయతనే మనీషయా ఇహ పశవో విశ్వరూపారమంతాం అగ్నిం గ్రహపతిమభిసంవసానాః తాన్ పూర్వః పరిగృహ్ణామి స్వాయతనే మనీషయా అయం పితॄణామగ్నిః అవాఢవ్యా పితృభ్యः తం పూర్వః పరిగృహ్ణామి అవిషన్నః పితుం కరతు అజస్రంత్వాగం సభాపాలాః విజయభాగం సమింధతాం అగ్నే దీదాయ మే సభ్య విజిత్యై శరదశ్చతం అన్నమావసథీయం అభిహరాణి శరదశ్చతం అవసథే సృజం మంత్రం అహిర్బుద్ధ్నియో నియచ్చతు ఇదమహమగ్నిజ్యేష్ఠేభ్యः రుద్రయజ్ఞం ప్రబ్రవీమి ఇదమహమింద్రజ్యేష్ఠేభ్యः రుద్రేభ్యో యజ్ఞం ప్రబ్రవీమి ఇదమహమింద్రజ్యేష్ఠేభ్యः ఆదిత్యేభ్యో యజ్ఞం ప్రబ్రవీమి పయస్వతీరోషధయः పయస్వద్విరుధాం పయः అపాం పయసో యత్పయः తే నమామింద్రసకం సృజా అగ్నే వ్రతపతే వ్రతం చరిష్యామి తచ్చకే జంతన్మే రాజ్యతాం వ్రతపతే వ్రతానాం వర్తపతే వ్రతం చరిష్యామి తచ్చకే జంతన్మే రాజ్యతాం ఇమాం ప్రాచీముదీచీం ఇషమోర్జమభిసగ్గుస్కృతాం బహుపర్ణామశుష్కాగ్రాం హరామి పశుపామహం యత్కృష్ణో రూపం కృత్వా ప్రావిశత్వం వనస్పతీనో తదస్వామేకవింశతిధా సంభరామి సుసంభృతా త్రేన్ పరధేగుస్తిస్రः సమిధः యజ్ఞాయురనుసంచరాన్ ఉపవేశం మే క్షణం దృష్టిం సంభరామి సుసంభృతా యా జాతా ఓషధయः దేవేభ్యస్త్రియుగం పురా తాసాం పర్వరాధ్యాసం పరిస్తరమాహరన్నో అపామ్యేధ్యం యజ్ఞియం సదేవకం శివమస్తు మే ఆచ్ఛేత్తావో మారిషం జీవాని శరదశ్శతం అపరిమితానాం పరిమితాః సన్నక్యేసు వృతాయకం ఏనో మానిగాంకతమచ్చనాహం పునరుత్థాయ బహుళా భవంతు బర్హిరోర్నామృదో స్యోనం పితృభ్యస్వాభరామ్యహం అస్మిన్ సేదంతు మే పితరः సౌమ్యాః రామः ప్రపితామహాశ్చానుగైः సహ త్రివృత్పలాసే దర్భः యాన్ ప్రాదేశ సంహితः యజ్ఞే పవిత్రం పోతృతమం పయోహవ్యం కరోతు మే ఇమౌ ప్రాణాపానౌ యజ్ఞస్యాంగాని సర్వశః ఆప్యాయయంతౌ సంచరతాం పవిత్రే హవ్యశోధనే పవిత్రే స్థ వైష్ణవీ వాయుర్వాం మనసా పునాతో అయం ప్రాణశ్చాపానశ్చ యజమానమపి కల్పత యజ్ఞేహ్యభూతాం పోతారౌ పవిత్రే హవ్యశోధనే విధివిః పృథివీం త్వయా యజ్ఞో జాయతే విశ్వదానిః अच्छेद्रं यज्ञमन्वेष विद्वान् तया होता सन्तनोत्यर्धमासान् त्रयस्त्रिगं शोषितन्तूनां पवित्रेण सहागैः शिवेयकं रज्जुरभिधानी अग्निजामुपसेवतां प्रसृगं साय यज्ञस्य मुखे उपदधाम्यहं पशुभिः सन्निहितं बिभृताम् इन्द्राय श्रुतं दधि उपवेशोऽसि यज्ञाय तां परिवेशमधारयन् इन्द्राय हविः कृण्वन्तः शिवश्चक्मो भवासिनः अमन्मयन् देवपात्रं यज्ञस्यायुष प्रयुज्यतां यरः पवित्रमतिनीताः आपो धारयमातिगुः देवेन सवित्रात् पोताः वसोः सूर्यस्य रश्मिभिः कान्दोः पवित्रे रज्जुं
सर्वापात्राणि सुन्धता एता आचरन्ति मधुमद्दुहानाः प्रजापतेर्यशसा विश्वरूपाः पक्वैर्भवन्तेरुपजायमानाः इह वैन्द्रो रमयतु गावः कोषास्था अयक्ष्मावः प्रजया सकं सृजामि राजस्पोषेण बहुला भवन्तीः ऊर्जं पयः पिन्वमाना घृतं च जीवो जीवन्तेरुपवत्सदेयं यौश्चेमं यज्ञं पृथिवी च सन्दुहातां धाता सोमेन सह वातेन वायुः यजमानाय द्रविणं दधातु उत्सन्दुहन्ति कलशं च दुर्बिलम् इडां देवीं मधुमतेकं सुवर्विदं तन्द्राग्ने जन्मतकं सोनतावत् तद्यजमानममृतत्वे दधातु कामधुक्षः प्रणो ब्रूहि इन्द्राय हविरिन्द्रियम् अमो यस्यां देवानां मनुष्याणां पयोहितं बहुदुग्धेन्द्राय देवेभ्यः हव्यमाप्यायतां पुनः वत्सेभ्यो मनुष्येभ्यः पुनर्दोहाय कल्पतां यज्ञस्य सन्ततिरसि यज्ञस्य त्वा सन्ततिमनुसन्तनोमि अधस्तमस्य विष्णवे त्वा यज्ञायापि दधाम्यहम् अद्भिररिक्तेन पात्रेण याः पूताः परिचेरते अयं पयः सोमं कृत्वा स्वायोनिमपि गच्छतु पर्णवल्कः पवित्रं सौम्यः सोमाद्धिनिर्मितः इमौ पर्णं च दर्भं च देवानागं हव्यशोधनौ प्रातर्वेषाय गोपाय विष्णो हव्यगं हि रक्षसि उभावग्ने उपस्तृणते उपवसन्तु मे अहं ग्राम्यानुपवसामि वाक्यं गोपतये पशूनो हरिः ओम्। अवादित्यः सत्यम् अग्निमेव तदादित्येन सायं परिषिञ्चति अग्निनादित्यं प्रातः सह यावदहो रात्रे भवतः तावदस्य लोकस्य नार्तिर्नरिष्टिः नान्तो न पर्यन्तोऽस्ति यस्यैवं विदुषोऽग्निहोत्रं जुह्वति यौचेन देवं वेद विराजमेव तैराप्त्वा यजमानो वरुन्धे एकादश दशता लभ्यन्ते एकादशाक्षरा त्रिष्टपो त्रैष्टभाः पशवः पशूनेवा वरुन्धे वैश्वदेवो वा अश्वः नानादेवत्याः पशवो भवन्ति अश्वस्य सर्वत्वाय नानारूपा भवन्ति तस्मान्नानारूपाः पशवः बहुरूपा भवन्ति तस्मात् बहुहस्तिकाये वदाय स्पोष पुष्टिमत्ति वराय स्पोष यास्तु प्रदक्षिणे दभिग्रोडन्दिकारभावयोवदन्तरदथाशकुन्तायः उभे वाचो वदति सा भगा एव गायत्रं चैत्रैष्टो भञ्चानुराजति उद्गाते वाशकुरे सा मा गायसि ब्रह्मपुत्र एव सवानेषु शंससि
वृषेव वाजी सुषुमतिरपीत्या सर्वतो नश्चकुने भद्रमावाद विश्वतो नश्चकुने पुण्यमावाद आपदं स्त्वं शाकुने भद्रमावाद तूष्णीमासीनस्सुमतिञ्जीगिद्धिरः यदुत्पतन् मुदाचिकर्कर्याथा बृहद्वादेम विदथे सुवीराः सोमस्य मा तव संवक्ष्यग्ने हरिः ओम स्वस्ति। श्री गुरुभ्यो नमः। हरिः ओम। रुद्रो वा अकामयता पशुमान् स्यामिति स एतं रुद्रायार्द्रायै प्रयङ्गवञ्चरं पयसि निरवपतो ततो वै स पशुमान् भवतो पशुमान् हवै भवति एतेन हविषा यजते यौचेन देवं वेद सोऽत्र जुहोति रुद्राय स्वाहार्द्रायै स्वाहा हिन्वमानायै स्वाहा पशुभ्यः स्वाहेति रक्षा वा इयमलोमकासीत्। हरिः ओम। ओम यथा वृक्षमशनिर्विश्वाः हन्त्यप्रति एवाहमद्यगीतवानक्षैर्बध्यासमप्रति तुराणामतूराणां विषामवर्जुषीणां समयितु विश्वतो भगो अन्तर्हस्तं कृतं मम ईडे अग्निं स्वावासुन्नमोभिरिह प्रासक्तो विचायत्कृतन्नाः रथैरिव प्रभारे वाजयद्भ्यः प्रदक्षिणं मरुतां स्तोमावृद्ध्यां वयञ्जाये मत्वया युजावृतामस्माकमंशमुदा वा भरे भरे अस्मभ्यामिन्द्रवरीयः सुगङ्क्रोधिप्रशत्रूणां मघवन् वृष्ण्यारुजा अजैशन्त्वा सल्लीखितमजैशमुत संवृधम् अविमृको यथा मथा देवामथ्नामि ते कृतम् उत प्रहामती दीवाजयति कृतमिव श्वग्ने विचीनोति काले यो देवकामो न धनं ऋणद्धि समित्तं रायसृजति स्वधाभिः गोभिष्टरे मामादिन्दुरे वाय्यवेन वाक्षुधं पुरुहूत विश्वे वयं राजासु प्रथमाधनान्यरिष्टासो व्रजनेभिर्जयेम कृतं मे दक्षिणे हस्ते जयो मे सव्य आहीतः गोजिद्भूयासमश्वजिद्धानञ्जयो हिरण्यजित् अक्षाः पलावतीन्द्युवन् दत्तगां क्षीरिणीमिव
सम्माकृतस्य धाराया धनुस्नाब्ने वनह्यत बृहस्पतिर्नः परिपातु पश्चादुतोत्तरस्मादधारादघायोः इन्द्रः पुरस्तादुतमध्यतो नः सखा सखिभ्यो वरीवः कृणोतु ॐ स्वस्ति। प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः।